नमस्काराः। श्रीगुरुभ्यो नमः। सुधीन्द्रं कौण्डिन्यं श्रुतिपथवितानाय निरतं षडाचार्यात् प्राप्तं द्वयमनुवरं श्रीधरगुरोः षडारेरङ्गार्यस्य च वरकृपा प्राप्तमनघं भजेऽहं गोविन्दं गुरुवरगणाग्र्यं कुलपतिं। नमः सर्वेभ्यः। अहं हिमांशु जोशी, अत्रत्य व्याकरण विभागस्य शोधच्छात्रः अस्मि। मम यः विषयः अस्ति पाण्डुलिपि ग्रन्थानां संरक्षणं संरक्षणस्य आवश्यकता च। तर्हि प्रथमतया किं पाण्डुलिपि नाम का बहुभिः उक्तम् अपि तस्य केचन पर्यायशब्दाः पाण्डुलिपिः मातृका ग्रन्थः, हस्तप्रतिः, लिपिग्रन्थः, आङ्ग्लभाषायां मैनुस्क्रिप्टः इति। तर्हि सर्वे प्रायः उच्यते यत् सप्ततिवर्षात् प्राक्तनं यत् हस्तलिखितं शास्त्रम् अथवा हस्तलिखितानि पुस्तकानि तदेव पाण्डुलिपिः। यत् प्राचीनकाले पुस्तकानि एव अद्यत्वे पाण्डुलिपि नाम्ना प्रख्यातानि इति वक्तुं शक्यते। तर्हि प्राक्काले संरक्षणं किं भवति, विविधाः पुस्तकालयाः आसन्। तत्रापि पुनश्च कालान्तरे पूर्वं किं भवति स्म, यदा राजानः भवन्ति स्म, राजानः तत्र संरक्षणं किं विश्वविद्यालयानां संरक्षकाः आसन्। तर्हि कालान्तरे यदा राजकालः नाम राजानां तावत् प्रभावः नासीत्, वैदेशिकानाम् आक्रमणादिकम् अभूत्, तस्मिन् काले मठमन्दिरादिषु अन्यच्च विविधसंस्थासु वैयक्तिकस्तरेपि संरक्षणम् अभूत्। यथा ज्ञानभारत मिशन् इत्यतः अस्माभिः श्रुतमपि किं तत्र संस्थाः सन्ति या गृहे गृहे गत्वा यत् तेषां किं पारिवारिकनिधिः इति उक्त्वा तैः संरक्षिता आसन्। तर्हि तद्रूपेण प्राक्काले किं जातं, पाण्डुलिपीनां संरक्षणम् अभूत्। तर्हि अनन्तरं किमस्ति, तर्हि पाण्डुलिपि ग्रन्थानां संरक्षणं कथं कर्तव्यं। तर्हि पद्यं प्राप्यते, उदकानलचौरेभ्यो मूषकेभ्यस्तथैव च रक्षणीयं प्रयत्नेन यत्नेन परिपालयेत्। किम् उदकः नाम जलं, जलात् रक्षणीयं, वह्नेः रक्षणीयं, चौरेभ्यः रक्षणीयं, मूषकेभ्यः रक्षणीयम्। अस्यैव श्लोकस्य पाठान्तरम् अपि प्राप्यते, तत्र उदकानिलचौरेभ्यो मूषकेभ्यः हुतासनात् इति अस्ति। तत्र अनिल शब्दस्य प्रयोगः अस्ति, यानी वायोः इति। तर्हि जलाद्रक्षणं यदि न क्रियते चेत्, यदा केऽपि सन्ति पाण्डुलिपि कीदृशा अपि स्यात्, धातुभूता स्यात् चेत् तत्र समस्या नास्ति, परञ्च किं नाम कर्गदभूता स्यात्, पत्ररूपेण स्यात्, तर्हि जलेन यदि आर्द्रा जाता चेत् तत्र तस्य विनाशः निश्चितः। पुनश्च अग्नेः, अग्निकारणात् पाण्डुलिपीनां नाशः जातः इति विषये तु सर्वैः उच्यते अपि। किं भारते तावन्तः पुस्तकालयाः आसन् यत्र अमूल्यनिधयः आसन्, वैदेशिकैः तत्र अग्निना सर्वे नाशिताः इति। तस्करेभ्यः, तस्कराः नाम चौराः। तर्हि इतः अद्यत्वे उच्यते यत् तस्मिन् देशे तावतः पाण्डुलिप्यः सन्ति, तस्मिन् देशे तावत्यः सन्ति। ताः पाण्डुलिपिः तत्र कथं गताः, तर्हि तस्करकार्यात्। केचन चौराः नीत्वा गतवन्तः, अथवा कैश्चित् स्वयमपि किं तेभ्यः विक्रीताः, यत् किं धनलोभात् स्यात् अथवा अन्यत् कस्मिंश्चिदपि लोभात् स्यात् अथवा भयात् स्यात्, तस्मात् स्वीकृताः। पुनश्च मूषकेभ्यः, मूषकाः तु किं नाम कर्गदानाम् अथवा पत्राणां नाशकाः एव, साक्षात् शत्रुभूताः एव। पुनः अनिल शब्दः यत्र पाठान्तरे प्राप्यते, तर्हि किं यदा विशेषतः कर्गदस्य कृते स्यात् अथवा पत्राणां कृते अपि, पत्रभूताः पाण्डुलिपयः, यदा वायुमध्ये किं जलस्य मात्रा भवति, प्रायेण भाषायां नमी इति उच्यते, तेनापि तत्र दोषः सम्भवति। तर्हि तस्मात् जलादपि तेषां रक्षणं कर्तव्यं। पुनश्च अपरमपि एकं पद्यं प्राप्यते, तैलाद् रक्षेत् जलाद् रक्षेत् रक्षेत् शिथिलबन्धनात् मूर्खहस्तेन दातव्यम् इति इदं वदति पुस्तकं। तर्हि तैलाद् रक्षणं कर्तव्यं। तत्र तैलपाते सति किं नाम विनाशः भविष्यति, पुनश्च तत्र किं नाम मलिनाः अपि भवन्ति, पुनश्च कालान्तरे विनाशः अपि सम्भवति। पुनश्च जलात् तु पूर्वस्मिन् पद्ये एव उक्तं, जलात् किमर्थं रक्षणीयम् इति, शिथिलबन्धनात् इति। यदा पाठनप्रसङ्गे गुरुभिः बोधितमपि आसीत् यत् पाण्डुलिपीनां क्रमः भवति, पुनश्च सम्यक्तया बन्धनं क्रियते। तर्हि तद् यदि शिथिलबन्धनं नाम सम्यक्तया बन्धिताः न स्यात्, तर्हि तत्रापि दोषस्य सम्भावना भवति। यतोहि लघुकीटाः अन्तः प्रवेशं कर्तुं शक्नुवन्ति। अन्यच्च किं नाम, यदि सम्यक्तया बन्धनं स्यात् चेत् यद् वायुभूतं जलं भवति नमी इति, तस्य प्रभावः तावत् न भवति। यदि सम्यक्तया बन्धनं न स्यात् चेत् तत्र नमी इत्यस्य प्रभावः अत्यधिकः जायते। पुनश्च मूर्खहस्तेन दातव्यम् इति। तर्हि मूर्खः,
यदा एकं पद्यं प्राप्यते यत् मूर्खस्य नास्ति औषधम् इति, तर्हि अन्येभ्यस्तु कथमपि रक्षणं कर्तुं शक्यते। यदि कथमपि तैले ते तैले मलिना जाताः, जलेन आद्री जाताः, शिथिलबन्धनेन नष्टाः, तत्र तु पुनः अपि कथञ्चित् प्रकारेण तेषां संरक्षणं कर्तुं शक्यते। परञ्च यदि मूर्खस्य हस्ते गताः तर्हि तु तस्य नाशः निश्चितः एव। एकं पद्यमस्ति, तत्र चपलतायाः नाम उत्कृष्टा चपलता का भवति इति बोधितमस्ति। मर्कटस्य सुरापानं पश्चात् वृश्चिकदंशनं तन्मध्ये भूतसञ्चारः यद्वा तद्वा भविष्यति। मर्कटः नाम वानरः, सर्वे जानन्ति, स्वभावात् एव चपलः भवति, स चञ्चलः। तस्य पुनः सुरापानं कारितः। सामान्येन वयं पश्यामः लोके, यः कोऽपि जनः सुरापानं पिबति चेत् सः कीदृशः भवति, नाम तस्य स्वभावः विपरीतः एव भवति। पुनश्च मर्कटस्य सुरापानं जातं, पुनः तस्मै एव मर्कटाय वृश्चिकेन दंशनं कृतं, पुनः तस्य चपला अन्यदपि वर्धिता, पुनः भूतसञ्चारः सञ्जातः। तर्हि भूतसञ्चारः ये जनाः दृष्टवन्तः स्युः अथवा भूतादीनां विषये किञ्चित् प्रत्यक्षं नापि दृष्टाः, इदानीं तु यन्त्रे सर्वेपि पश्यन्ति, तत्र कीदृशी चपलता भवति। तर्हि तस्मादपि दुर्दशा मूर्खस्य भवति। यदि मूर्खस्ते ते गताः, पुस्तकानि गतवानि, पुनः पाण्डुलिपयस्तु अमूल्यनिधयः सन्ति, तर्हि तेषां तु दुर्दशा एव स्यादिति, तस्मादपि रक्षयितव्यम्। पुनः पाण्डुलिपिना सह अथवा पुस्तकेन सह व्यवहारः कीदृशः कर्तव्यः इति उक्तमस्ति। शम्भुष्यं सदपत्यवत् परकरात् रक्षं निजक्षेत्रवत् संशोध्यं व्रणितांगवत् प्रतिदिनं वीक्ष्यं च सन्मित्रवत् बध्यं बध्यवदश्लयग दृढ़गुणैः स्मर्यं हरेर्नामवत् नैवं सीदति पुस्तकं खलु कदाप्येतद् गुरूणां वचः। तर्हि सत्पुत्रवत् अलङ्करणीयम्। यथा कोऽपि पिता भवति, स्वस्य सत्पुत्राय तस्य कृते यदपि स इच्छति, सम्यक् वस्त्रम् अपेक्षते, सम्यक् भोजनम् अपेक्षते, सर्वम् आभरणानि अपेक्षते, सर्वमपि पूरयति। तद्वदेव पुस्तकानाम् अलङ्करणं कर्तव्यं सम्यक्तया। किं भाषायाम् उच्यते चेत् जिल्द इत्यादिकं कृत्वा सम्यक्तया, यत्र कोऽपि हानिः न स्यात् तादृशे वातावरणे स्थापनीयं। पुनः निजभूमिवत् संरक्षणीयं। कस्मात्? परकरात्। यथा स्वस्य कस्यापि भूमिः अस्ति, सः अपरस्मै न ददाति। यतोहि ददाति चेत् पुनः सः प्रत्यावर्तयेत् अथवा कब्जा इति वदन्ति भाषां, तत् कुर्यात्। तद्वदेव पुस्तकानां स्वभूमिवत् संरक्षणं कर्तव्यम्। अस्य कृते उच्यते अपि लेखनी पुस्तकं चैव परहस्ते न दीयते इति। तदेव, तर्हि अन्यस्य हस्ते न दातव्यं। पुनश्च संशोधनीयं कथं? व्रणिताङ्गवत्। यदा कस्य व्रणः भवति, व्रणः जायते चेत् तत्र यदा संशोधनं क्रियते सम्यक्तया शनैः विचार्य, तेन संशोधनेन तत्र किमपि अन्यत् क्षतिः न स्यात्, तादृशं कार्यं क्रियते। तर्हि यथा व्रणितस्य अङ्गस्य संशोधनं भवति, तथैव पाण्डुलिपीनाम् अथवा पुस्तकानां संशोधनं क्रियते। यदि करणेन अन्यत् दोषः न जायेत, पुरातनस्य दोषस्य च दूरीकरणं शमनं भवेत्। पुनश्च सन्मित्रवत् वीक्षणीयम्। यथा वयं स्वस्य यत् सन्मित्रं भवति, तर्हि सन्मित्रस्य लक्षणं तु सम्यक् उक्तमेव अस्ति, तद्विषये न गच्छामः। तर्हि सन्मित्रं यथा वीक्षयामः, केचन जनाः भवन्ति, प्रगाढा मित्रता भवति चेत् तेषां तादृशः व्यवहारः भवति, अहं तस्मै न पश्यामि चेत् मम दिनमेव न चलति। तर्हि तादृशमेव किं पाण्डुलिपीनां पुस्तकानां विषये अस्माकं व्यवहारः स्यात्। पुनश्च केशवत् बन्धनीयम्। अद्यत्वे तु तथा नियमाः न सन्ति, परञ्च प्राक्काले उच्यते स्म यत् केशः सदैव बन्धनीया एव। महाभारतप्रसङ्गे अपि आयाति यत् केश उद्घाटनं कृतं चेत् महाभारतं जातम् इति जनाः वदन्त्यपि। तर्हि यथा केशाः बन्धनीयाः एव इति नियमः भवति स्म, तथैव पाण्डुलिपयः सदैव बन्धनं कृत्वा एव स्थापनीयानि, यदा नाम पठनापेक्षया अन्यत् यदापि स्थापनीयं चेत्। पुनश्च हरेर्नामवत् स्मर्तव्यं। तस्य स्मरणं वारं वारं, यथा किं वदन्ति यत् किमपि ये कथाकाराः भवन्ति अथवा धर्मगुरवः भवन्ति, ते वदन्ति किमपि कार्यं करोतु मनसि हरिनामस्य स्मरणं भवेदेव, तेन किम् अस्मात् संसारात् मुक्तिः भविष्यति। तद्वदेव पाण्डुलिपीनां स्मरणं कर्तव्यम्। अस्माभिः पठितं किमपि कार्यं स्यात् चेत् तस्य स्मरणं मनसि भवेत्, तेन किं ज्ञानस्य दृढता भवति। परन्तु अस्य मुख्यं किम् अस्ति? तस्य किं नाम विषयस्य दृढीकरणम् अनेनैव। पाण्डुलिपीनां संरक्षणस्य प्रमुखं प्रयोजनं तु तदेव अस्ति, तत्रस्थं यद् गानमस्ति तस्य विस्मरणं न भवेत्। केवलं पुस्तकानि संशोध्य स्थापनेन न किमपि भवति, तर्हि तस्य कृते स्मरणम् अत्यावश्यकम् अस्ति।
पुनश्च बाह्य पर्यावरण रक्षणम् इत्येतत् सर्वं पूर्वं महोदयः अपि बोधितं। किमस्ति यद् सूर्यस्य प्रकाशे यदि ते स्थाप्यन्ते चेत् तत्र किं नाम कर्गदः तु शनैः शनैः जीर्णः भवति सूर्यप्रकाशप्रभावेण। तत्रत्य या मषि भवति स्याहि इति उच्यते, तदपि क्षणे किं नाम शनैः शनैः क्षीणा भविष्यति। पुनश्च वर्षाकाले जलप्रभावेण आर्द्रा भवितुं शक्नोति। अपि च किं नाम अस्ति अन्यत् सूर्य तदपि तदपि उक्तमस्ति यद् यदि कथमपि पाण्डुलिपिः आर्द्रा जाता चेत् तस्य किं नाम आर्द्रत्वं दूरीकरणाय अपि तत् सूर्यप्रकाशे न स्थापनीयं। तादृशे स्थाने प्रकोष्ठे स्यात् यत्र सूर्यप्रकाशः न स्यात्, परञ्च तत्र किं नाम किञ्चित् किञ्चित् घर्मः स्यात्, वातावरणं घर्मभूतं स्यात्, तत्र तेषां शुष्कीकरणं कर्तव्यम्। तर्हि पाण्डुलिपिः बन्धनीया इत्यादिकं तु पूर्वमेव उक्तमेव अस्ति। अन्यत् किमस्ति, जीवाः ये भवन्ति, पृथक् पृथक् जीवाः। फङ्गस् इति वयं जानीमः एव, आर्द्रताकारणेन जायते। पुनश्च भुकुडि इति किमस्ति, सम्यक्तया तु अहमपि न जानामि, कुत्रापि पठितम् अस्ति, तदेव लिखितं, तद्विषये तथा न जानामि। तेभ्यः रक्षणाय किमस्ति, यत्र अस्माभिः भवनं पाण्डुलिपि ग्रन्थागारः स्थापनीयः, तत्र किमपि अस्ति यत् आर्द्रतायाः मापनम् एतावत् स्यात्, नाम तापमानस्य एतावत्, आर्द्रतायाः एतावत् इति पृथक् पृथक् तत्र अनुपातः दत्तः अस्ति। ये विशेषज्ञाः सन्ति तैः, तर्हि तस्य पालनं कर्तव्यं। पुनश्च थाइमल चिकित्सा कापि विधिः अस्ति। यदि तत्र कथमपि ते जीवाः प्रविष्टाः चेत् तेषां नाशनाय इयं विधि, चिकित्सा विधि प्रयुज्यते। अन्यच्च विविधजीवाः सन्ति ये पाण्डुलिपीनां शत्रुभूताः सन्ति, तेभ्यः कथं रक्षणं कर्तव्यम् इति। तैलपायिकः, तिलचट्टा अथवा किमुच्यते अस्माभिः, मया इदानीं विस्मृतम्, अन्यदपि एकः नाम अस्ति, कॉकरोच इति। तर्हि तद् भवति। पुनः रजतकीटः। तर्हि एभ्यः रक्षणाय प्रथमतया किमुक्तं, प्रकोष्ठे खाद्यवस्तूनि नानेतव्यानि इति। यतोहि तिलचट्टा स्यात्, रजतकीटः स्यात्, ते प्रथमः आकर्षिताः खाद्यवस्तुप्रभावादेव भवन्ति। तर्हि प्रथमस्तु तदेव कर्तव्यं, यत्र पाण्डुलिपिग्रन्थाः स्थापिताः सन्ति तत्र खाद्यवस्तूनां प्रवेशः न स्यात्। पुनश्च तेषां मध्ये मध्ये अत्र उक्तमासीत् यत् 6 फीट् अन्तराले एतद् नेप्थिन् इति किमपि औषधविशेषः अस्ति, तस्य स्थापनं कर्तव्यं। तस्य गन्धप्रभावेणापि ते कीटाः दूरी भवन्ति, दूरं गच्छन्ति। पुनः यदि कथमपि तेषां तत्र प्रवेशः जातः चेत् विषौषधानां सेचनं कर्तव्यं। विषौषधानां सेचनेन ते म्रियन्ते अथवा दूरी भवन्ति। तर्हि अत्र अवधेयः विषयः अस्ति, विषौषधानां यत् सेचनम् अस्ति तत् पाण्डुलिपीनां पुस्तकानां वा उपरि न कर्तव्यं। तेनापि ते मलिना भवितुं शक्नुवन्ति, नाम ते सम्यक्तया अपसार्य पुनः प्रकोष्ठे कर्तुं शक्यते। अग्रे पुनः पुस्तककीटः, शोषिडः इत्यपि जीवविशेषौ। तर्हि एभ्यः नाशनाय किमस्ति, बाष्पचिकित्सा करणीया इति अस्ति। तर्हि बाष्पचिकित्सा किं नाम, तत्र औषधद्वयं किमपि अस्ति, एथिलीन् ऑक्साइड इति तथा कार्बन डाइऑक्साइड इति तु वायुविशेषः। तयोः वायुयोः मेलनं कृत्वा तत्र बाष्पनं कर्तव्यम् इति यन्त्रविशेषस्य माध्यमेन। एतेन अनयोः जीवयोः नाशः भवति। पुनः वल्मीककीटः, किं नाम उच्यते अस्य, दीमक इति, भाषायां दीमक इति उच्यते। अयं सर्वाधिकः विनाशकरः जीवः। पुस्तकानां कृते स्यात्, कर्गदस्य कृते स्यात्, पत्राणां कृते स्यात्। वयं पश्यामः दारु इत्यस्यापि विनाशकः भवति अयं जीवः। तर्हि मुख्यतः अस्य जीवस्य प्रभावः मृत्तिकातः बहिः आयाति। तर्हि प्रथमतया अस्य कृते किं नाम, अस्माद् रक्षणाय किं कर्तव्यम् अस्ति, यदा भवनं निर्मीयते तदैव तत्र भूमौ, पूर्वं निर्माणात्र भूमौ अपि, अत्र भित्तिमध्ये अपि अधः यत्र किं नाम मूलं स्थाप्यते भित्तेः, तत्रापि कोल्तार् इति अथवा कियोशोट् इति तेषां पूर्णं कर्तव्यम् अस्ति। तेन तत्र किं तस्य प्रभावः तावत् न भवति। कथञ्चित् अस्माभिः दृष्टं कालान्तरे तत्र तस्य प्रभावः जातः चेत् पुनरपि भूमेः उत्खननं कृत्वा, इति सोडियम आर्सेनिट इति अस्ति, पुनश्च DTT इति अस्ति, इत्यनयोः घोलं कृत्वा तत्र भूमेः पूरणं कृत्वा पुनः तत्र समतलं कर्तव्यं। तत्रापि किमपि नाम मानम् अस्ति कि कियत् जले कियत् स्थाप्य, कियत् अन्तराले कियत् स्थापनीयम् इत्यस्य सर्वं मानम् अस्ति तस्य कृते अपि। पुनश्च आधुनिककाले ये संरक्षणोपायाः क्रियन्ते, सर्वकारीयस्तरे अपि क्रियन्ते, वैयक्तिकस्तरे अपि क्रियन्ते, विविधयोजनाः निर्मीयन्ते। यथा अस्माभिः दृष्टमपि तत्र
ज्ञान भारतम इति मिशन तत्र तादृशा बहवः योजनाः सन्ति। तन्माध्यमेन किं यन्त्रीकरणं भवन् अस्ति पाण्डुलिपीनां। पुनः यन्त्रीय प्रतिलिपि निर्माणं प्राक् काले तु किम् आसीत्, पृथक्तया यदि प्रतिलिपिः करणीया चेत् पुनः लेखनीयं भवति स्म, यदि तावत् अधिकः प्रयासः अधिकः श्रमः भवति। परन्तु अद्यत्वे यन्त्रे प्रतिलिपि निर्माणं भवति, तत्करणेन पुनः तस्य मूलप्रतिलिपेः पुनः आवश्यकता न भवति, तत् संस्थाप्यापि अन्यत् कार्यं कर्तुं शक्यते। पुनश्च विविधरसायनप्रयोगः, यदि तत्र कथमपि जीर्णता सञ्जाता चेत् अग्रे पुनः जीर्णता न भवेत्, अथवा जीर्णता न जाता अस्ति चेत् जीर्णः शीघ्रं न भवेयुः, तदर्थं विविधप्रकारकः रासायनिकः भवति, तत्र स्थापनं भवति पुनः, अथवा तत्र सम्यक्तया आलेपनं कृत्वा तेन तेषां संरक्षणं क्रियते। पुनः सूचीनिर्माणं किमुच्यते, कैटलॉग निर्माणम् इत्युच्यते। विविधाः पाण्डुलिपयः सन्ति, तेषां संरक्षणाय यथा मम मित्राणि सन्ति, वित्राः धरोहर इति संस्थायामपि सन्ति, तत्रापि तत्कार्यं भवन् अस्ति। तर्हि तत्र किं सूचीनिर्माणं भवति, यत् एताः पाण्डुलिपयः सन्ति, तर्हि तेषां सूचीनिर्माणं भवति। पुनः पाठ्यक्रमप्रवेशः, इदानीं किञ्चित् स्तरे जायमानमपि स्यात्, अस्य तु मुख्यः कार्यः अस्ति यत् प्राक्कालादेव पाठ्यक्रमे प्रवेशः स्यात् पाण्डुलिपीनां। तेन पाण्डुलिपिग्रन्थानां स्वयमेव संरक्षणं भवति। यदि जनाः पाण्डुलिपिविषये ज्ञास्यन्ति चेत् स्वयमेव किं भविष्यति, तेषां संरक्षणं भविष्यत्येव। पुनः सम्मेलनानि यथा अनुदिनं जायमानानि सन्ति, तदपि पाण्डुलिपीनां संरक्षणाय कृते बहु आवश्यकाः सन्ति। पुनश्च किं मम विषये आसीत् यत् संरक्षणस्य का आवश्यकता अस्ति। यदि संरक्षणं न क्रियते चेत् किम् एतादृशाः भवितुमर्हन्ति पाण्डुलिपयः, येषां नाशस्य केचन अत्र चित्राणि स्थापितानि सन्ति। अतः पृथक् पृथक् जीवानां कथं विनाशः कुर्वन्ति, तत् कानिचन चित्राणि अत्र स्थापितानि सन्ति मया। तर्हि का संरक्षणस्य आवश्यकता इति चेत्, तर्हि ज्ञानस्य स्रोतभूतानि रत्नभूतानि सन्ति अस्माकं कृते पाण्डुलिपयः, तर्हि तेषां संरक्षणम् अत्यावश्यकं भवति। पुनश्च अस्माभिः उक्तं विविधाः जीवाः सन्ति, विविधाः तत्र किं नाम विधयः सन्ति, यैः तेषां नाशः सम्भाव्यमस्ति, तर्हि तेभ्यः रक्षणं तु अत्यावश्यकमेव अस्ति। तस्मात् संरक्षणस्य अत्यावश्यकता अस्ति। नमो नमः।